संविच में ज्ञात्रंच में सूक्ष्म में प्रसूक्ष्म में सीरंच में लयश्च में अर्धंच में अमृतंच में यक्ष्मंच में नामेच में जीवादुष्ट में दीर्घायुक्तंच में निमित्तंच में वैंच में सुगंच में क्षीणंच में सोषाच में सुजनंच में शुद्धोदकेन स्नापयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि पोसेन्नि समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि स्नानानन्तरं एकवेणि रुद्राय नमः अक्षतान् समर्पयामि रामस्तं देवानामसि धूपम् आघ्रापयामि स्थाविदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि సార్ ఒక అరటిపండు తీసుకోండి ఒక అరటిపండు పాదయామి శుద్ధ ఆచమనీయం సమర్పయామి మనోన్మనాయ నమః తాంబూలార్ధ అక్షతాన్ని సమర్పయామి ప్రవేశేయండి తాంబూల చరణానంతరం శుద్ధ ఆచమనీయం సమర్పయామి లక్ష్మీరాక్షస్యాం కేతయా మాసకం సృజామసి శుద్ధ ఆచమనీయం సమర్పయామి ఇది ఇచ్చేసేయండి తమలపాకుతో నీళ్ళు తీసుకొని స్వామివారి చుట్టుపక్కల పన్నాలు పెట్టి अघोरेष्टमे प्रियंचमे कामष्टमे कामष्टमे सोमनदष्टमे भद्रंचमे श्रेयष्टमे वस्यष्टमे यशष्टमे भगष्टमे द्रुवणंचमे यंताचमे धत्ताचमे क्षेमष्टमे निरतिष्टमे विष्पंचमे महष्टमे संविच्चमे अज्ञातरंचमे सोष्टमे सोष्टमे सीरंचमे लयष्टमे आर्दंचमे अमृतंचमे यक्ष्मंचमे नावीच्चमे जीवादुष्टमे दीर्घायुत्वंचमे नमित्तंचमे हयंचमे सुगंचमे शयनंचमे सोषाचमे सुदनंचमे ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमण्यमवतोदैषवे नमः नमस्ते अस्धन्वने बाहुभ्यामृते नमः यादहे शिवतमा शिवं बभूवते धनुः शिवाशरव्याय तवतया नो रुद्रमुडया यादे रुद्रशिवातनोर्घोरापापकाशिनी अयानस्तन्वाशन्तमया गिरिशन्ताभिचाकषीः यामिषं गिरिशन्तास्तैर्भर्ष्यस्तदे शिवांगिरत्रदांकुरमाहिगं से पुरुषं जगतो शिवेन त्वागिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असतो अद्य भोजसि भक्ता प्रथमो देव्योऽभिषको अयिकुष्ठसर्वाञ्जम्भयन् सर्वाश्रयादिधान्यः असो यस्ताम्रो अरुणोदभ्रुसमङ्गलः ये चेमागुं रुद्राभितो दिक्षु सदा सहस्रवैशाखं मेडयिमहे असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपादृषण्णदृषण्णदहार्यः उतैनं विश्वाभूतानि मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मनुषे अधो येऽस्य त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्मयोराज्ञोर्ज्यां याश्च देहस्तैषवः परादा भगवोपा भवत्यनस्तकं सहस्राक्षसते कृते निशीरिशल्यानां मुखाशुवोणस्तुमिनाभवा विद्यन्नृत्तवर्धिनो हिल्यबाणवागुमुता अनेशन्नस्य शुभाभुरस्य निशङ्कृतिः यादेः त्रिमेषिष्टमहस्ते बभूवदेधिनः अजास्मान् विश्वदस्मै यक्ष्मया वरिभुजा नमस्ते अस्त्वायुधयानादिताय कृष्णवे भाभ्यामदितेन बाहुभ्यां नवधन्वने परिते धन्मनो हेतरस्मान्वक्तु विश्वदः अधो यस्तवारे अस्मिन् देहितं नमस्ते सुभगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्र्याग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः स पंचामृतों ఒకసారి नमो हिरण्यवाहवे नान्य नमो नमस्कृताभिभ्यो जिघागुं सद्यो श्रद्धां पदये नमो नमो स्मृभ्यो नक्तञ्चरभ्यक्रवन्तानां पदये नमो नमो श्रीशिने गिरिचराय कुलञ्चानां पदये नमो नमः शिशुमद्भ्यो धन्वाभ्यष्टभो नमो नमः धन्वानेभ्यः प्रतिधानेभ्यष्टभो नमो नमः आयच्छेभ्यो श्रीभ्यष्टभो नमो नमः श्रेभ्यो विद्येभ्यष्टभो नमो नमः आसीनेभ्यश्रयानेभ्यष्टभो नमो नमः सुमद्भ्यो जाग्रद्भ्यष्टभो नमो नमस्तेभ्यो यावद्भ्यष्टभो नमो नमः सभाभ्यः सदावद्भ्यष्टभो नमो नमः अश्वेभ्यो शुभद्भ्यष्टभो नमः नमः व्याधिनीभ्यो विद्यन्तीभ्यष्टभो नमो नमः गणाभ्यष्टभो नमो नमः वृक्षेभ्यो वृत्सवद्भ्यष्टभो नमो नमः व्रातेभ्यो व्रातवद्भ्यष्टभो नमो नमः गणेभ्यो गणपतिभ्यष्टभो नमो नमः विरूपेभ्यो विश्वरूपेभ्यष्टभो नमो नमः महद्भ्याक्षुल्लकेभ्यष्टभो नमो नमो रतिभ्यो रतिभ्यष्टभो नमो नमः रथेभ्यः रथवद्भ्यष्टभो नमो नमः सेनानिभ्यष्टभो नमो नमः क्षत्रभ्यस्सङ्ग्रहीतभ्यष्टभो नमो नमस्तक्षभ्यो रथकारेभ्यष्टभो नमो नमः कुलारेभ्यः कर्मारेभ्यष्टभो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यष्टभो नमो नमः ईशकृभ्यो धन्वकृभ्यष्टभो नमो नमः मृगैभ्यः
भवेष्पणिभ्यष्टभो नमो नमः श्वाभ्येष्वपदिभ्यष्टभो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरीशाय विष्टाय च नमो वेधिष्ठमाय यशमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परशीयसे च नमो वृद्धाय संवर्धने च नमो क्रियाय च प्रथमाय च नमः आशवे च अजिराय च नमः श्रीक्रियाय च श्रीक्रियाय च उर्व्याय च सोर्म्याय च नमः परम्याय च पर्णशद्याय च नमः कर्माणाय च अभिज्ञते च नमः आख्याते च प्रक्षेते च नमः वक्तृकेभ्यो देवानागमृतेभ्यो नमो क्षीणकेभ्यो नमो वचनवत्केभ्यो नमामि वत्या जापे अंतस्पदे दरिद्रमेया येषां पुरुषाणाम् येषां पशूनां माभेर्मारोमो येषां किञ्चनामवतु याते रुद्रशिवादनो शिवा विश्वाः भेषटी शिवा रुद्रस्य भेषजीदयानामृजीवसे हिमागुं रुद्रवसे वर्धने क्षेद्वीराज प्रवरामहे मदं यथा नश्रमसद्यपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नादरं रुडानो रुद्रोतनो मे तदे क्षेद्वीयाजन सावधेमते यच्छञ्जयो शनिराजे पितादस्य मदरुद्रप्रणीतौ मानस्तो केदन येमान आयुष्मानो घोषमानो श्वजुरीरशः वीरान् मानो रुद्रामदवधीष्पन्तो नमसावधेमते आरात्ते गोघ्नवते पुरुषक्ने क्षेद्वीयास्मेते अस्तु रक्षा च न अधिदेव ब्रो यदा च न शर्म चेद्व्रहाः सुयुष्वतं कर्तदैवानं मृगन्नैव उपात्मुग्रं मृडाय ऋत्रे रुद्धस्त्वानो अन्यन्ते अस्मिन्नवन्तसेनाः पर्णारुद्रस्य हेतुमुक्तवर्त्यश्चिन्मदीर्घायोः अवस्थिरामघवद्यस्तनुषमिन्वस्तो कातनयामुडया मेढष्टमशिवतमशिवोनस्मना भव परमे वृक्षाय युन्धाय कुर्तिं वसानाचरविनाकं विप्रदाकैः विकीर्तविरोधनमस्ते भगवः यास्ते सहस्रकं मेधयोन्यमस्मिन्नवन्तदाः सहस्राणि सहस्रदावाहोऽस्तु वेदयः तासामेषाणः प्राचीनां काकृति सहस्राणि सहस्रयोरुद्राधुन्यां तेषाकुं सहस्रयोजने धन्वान् जन्मसि अस्मिन् महत्यन्नवेन्दरिक्षवाधि नीलग्रीवाश्रिदिगण्ठः शर्वाधाक्षमाचराः नीलग्रीवाश्रिदिगण्ठादपगो रुद्रापश्यदाः ये वृक्षेषु तस्मिञ्चरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विशिखासत्यमर्जिनः ये अन्नेषु विद्यन्ति पात्रेषु पदो जनानो ये पदां पदरक्षैर्वृदायुविदः एते यद्धाने प्रजन्ति सुखावन्तो निशङ्किनः ये तावन्तश्च भूयाकुं सदिशो रुद्रावदस्रे येषाकुं सहस्रयोजने वधन्वानि धर्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे द्वियेषामन्नं वातो वरुषवशवस्तेभ्यो च प्राचेद्रदक्षिणां च प्रतीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयञ्चुतयं दुष्मयश्च नो द्वेषितं भोजं भेधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकबन्धना मृत्योर्मुक्षयवामृतः सदाशिवों సార్ పంచామృతాలు అయిపోయినాయా ఏం మామూలు నీళ్ళతో చేస్తారు దాంట్లో ఈ తీర్థం దాంట్లో కలుపుతారుగా కొంచెం నీళ్ళతో చేయండి ఓం మగ్నా విష్ణు సజుసేమావర్ధంతవాన్ గ్రహ జిమ్నైర్వాజేభిరాకృతం వాజష్టమే ప్రసవష్టమే ప్రజదిష్టమే ప్రతిదిష్టమే ధీతిష్టమే కృతిష్టమే స్వరష్టమే శ్లోకష్టమే శ్రావష్టమే శుదిష్టమే జ్యోతిష్టమే సువష్టమే ప్రాణష్టమే పానః चमे व्यानश्चमे सुष्टमे चित्तंचमाधीतंचमे वाक्चमे मनश्चमे चक्षुष्टमे श्रोत्रंचमे दक्षुष्टमे फलंचमे ओजश्चमे सहश्चमे आयुष्चमे जराचमे आत्माचमे तनोश्चमे शर्मचमे वर्मचमे गाणचमे स्थानचमे परोगमश्चमे शरीराणचमे ज्येष्ठ्यंचमाधिपत्यंचे मन्युश्चमे हामश्चमे मश्चमे भश्चमे जयमाचमे हिमाचमे वरिमाचमे प्रतिमाचमे वर्षमा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वधश्च मे त्वेष मे रीरा च मे मोदश्च मे जातं च मे शिवानं च मे सूक्तं च मे सुहृतं च मे वेत्तं च मे वेद्यं च भूतं च मे भविष्यच्च मे सुष्पदो वृत्ता अत्यदष्टदशाङ्गुलं पुरुषे वेदकं सर्वं यद्भूतं यच्च हव्यं वदां तत्त्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो ज्यायाकृष्टपूरुषः पादोऽस्य विश्वाभूतानि निर्बाधस्यामृतं दिवि निर्बाधोर्धवदयि पुरुषः पादोऽस्येह भवात् पुनः ततो विष्पन्यक्रामत् सा शनानशनै अभि तस्माद् विराट् जायत विराजवधिपुरुषः स जातोऽत्यरिष्यत पश्चाद्नो पुरः यत्पुरुषेण हविषः देवायज्ञमतं वदा सन्तोऽस्यासीदाज्यं ग्रीष्मयज्ञशरद्दविः सप्तास्यासन् परधयः त्रिसप्ततमः कृताः देवायज्ञनन्दन्वानाः अवत्नन् पुरुषं वशं अञ्जये छन्दाकं सजज्ञे तस्मात् एजस्तस्माद् जायत तस्मादश्वा जायन्त एकेचोभयाधा गावो यज्ञे तस्माज्जातः जावयः यत्पुरुषं वेदतुः परिधाव्य कल्पयन् कङ्किमस्य गो बाहु
कावूरुबाधा उच्यते ब्राह्मणो स्वमासीत् बाहुराजन्यः कृतः ऊरुदस्य द्वेष्यः पद्भ्यागुं शूद्रो जायत चन्द्रमा मनसो जातः चक्षुः सूर्यो जायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुर्जायत नाभ्य आसीदन्तरिक्षं श्रीविष्णोद्योत्सववर्तत पद्भ्यामृतिश्रोत्रातु नालोकाकुम्भकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवन्नं तमस्तुपारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विविधनुदास्ते नादा पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशतस्रः तमेवं विद्वान् अमृतयः भवति नान्यः पन्थाय नाय विद्यते यज्ञेन यज्ञमयन्ति देवाः तान् धर्मान् प्रमाण्यास वेदो ममावः तामहावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्द्येयङ्गामश्वं पुरुषाणाम् अश्वपूर्वामृतमध्यामस्तिनादिप्रबोधिनीं श्रियं देवीं श्रीन्मादेवी जुषदां कांसोऽस्मितां हिरण्यप्राकारामार्द्राञ्जलन्तीं नृत्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां हिमह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्वतां त्वारुणे आदित्यवन्ने तपसोऽसि जातो वनस्पतिस्ववृक्षोऽधविल्वः तस्य फलानि तपसानन्दमायान्तरायाश्च बाह्या लक्ष्मीः वै त्वां देवसः कीर्तिश्रमणासः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमुदातु मे क्षत्रिवासामलां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसमर्थं च सर्वानन्नद मे गृहात् नन्दद्वारान्निराधर्षां नित्यपुष्टां करीषिणीम् ईश्वरीगुं सर्वभूतानां तां ह्यप्ये श्रियं मनसः कामाकूतिं वाच सत्यमशीमहि पशूनागुमरोमन्यस्तमये श्रीः श्रीराम्यशः कर्दमेन प्रजाभूता मयि सम्भवकर्दमा श्रियं वासे मे कुले मातरं बद्धमारणीम् आपस्रजन्तु सिद्धानि चक्लीतपसमे गृहे निच देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां बद्धमारणीं चन्द्रोमरातयेतो निधात वेदः स नः परुषदुर्गान् विश्वाणायो सिन्धुं निरुदात्यग्निः तामग्निमन्नां तपसा ज्वलन्तीं वैरोचनीं कर्णफले जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्ने त्वं पारयानव्योऽस्मान् स्वस्तिभिरति दुर्गान् विश्वः भूष्टपृथ्वी बहुलानूर्विह्वातोकादनयाशयोः विश्वाणो दुर्गः जातवेदस्सिन्धुन्दनावातिरुजातु पर्षि अग्ने त्रिवं मनसा गुणानोऽस्माकं बोध्यविदातनूनः पृतनाजितकुं सहमानमुग्रमग्निं फें परमात्महस्तातु स नः परुषदुर्गान् विश्वाक्षामद्देवोजिरुदात्यग्निः परत्नोषकमीड्योद्धरेषु